श्रीमद्भागवत महापुराणम् माहात्म्यम् अथ तृतीयोऽध्यायः। सूत उवाच अथोद्धावस्तु तान् दृष्ट्वा कृष्णकीर्तनतत्परान् सत्कृत्यार्थपरिष्वज्य परीक्षितमुवाचः। उद्धव उवाच धन्योऽसि राजन् कृष्णैकभक्त्या पूर्णोऽसि नित्यदा यस्त्वं निमग्नचित्तोऽसि कृष्णसङ्कीर्तनोत्सवे। धन्योऽसि राजन् कृष्णैकभक्त्या पूर्णोऽसि नित्यदा यस्त्वं निमग्नचित्तोऽसि कृष्णसङ्कीर्तनोत्सवे। कृष्णपत्नीषु वज्रे च दृष्ट्वा प्रीतिप्रवर्तिता तवोचितमिदं तात कृष्णदत्ताङ्गवैभव। द्वारकास्थेषु सर्वेषु धन्या इति न संशयः येषां व्रजनिवासाय पार्थमादिष्टवान् प्रभुः। श्रीकृष्णस्य मनश्चन्द्रो राधास्य प्रभयान्वितः तद्विहारवनं गोभिर्मण्डयन् रोचति सदा। कृष्णचन्द्र सदा पूर्णस्तस्य षोडशया कलाः चित्सहस्रप्रभाभिन्ना अत्रास्ति तत्स्वरूपतः। एवं वज्रस्तु राजेन्द्र प्रपन्नभयभञ्जकः श्रीकृष्ण दक्षिणीपादिस्थानमेतस्य पर्वते अवतारित्र कृष्णेन योगमायाति भावितः तद्बलीनात्मविस्मृत्यासीदन्त्येते न संशयः। रीते कृष्णप्रकाशं तु स्वात्मबोधो न कस्यचित् तत्प्रकाशस्तु जीवानां मायया पीहितः सदा। अष्टाविंशे द्वापरान्ते स्वयमेव यदा हरिः उत्सारयन् निजां मायां तत्प्रकाशो भवेत्तदा। स तु कालो व्यतिक्रान्तस्तेनेदमपरं शृणु अन्यदा तत्प्रकाशस्तु श्रीमद्भागवताद् भवेत्। श्रीमद्भागवतं शास्त्रं यत्र भागवतैर्यदा कृत्यां कीर्त्यति श्रूयते चापि श्रीकृष्णस्तत्र निश्चितम्। श्रीमद्भागवतं यत्र श्लोकं श्लोकार्धमेव च तत्रापि भगवान् कृष्णो वल्लवीभिर्विराजति। भारती मानवं जन्म प्राप्य भागवतं नयैः श्रुतं पापं पराधीनैरात्मघातस्तुतैः कृतः। श्रीमद्भागवतं शास्त्रं नित्यं यै परिसेवितं पितुर्मातौ स भार्याय कुलपङ्क्तिसुतारिता विद्या प्रकाशो विप्राणां राज्ञं शत्रुजयो विषं धनं स्वास्थ्यं च शूद्राणां श्रीमद्भागवताद् भवेत्। योषितामपरीषां च सर्ववाञ्छितपूरणम् अतु भागवतं नित्यं को न सेवित भाग्यवान्। अनेकजन्म संसिद्धा श्रीमद्भागवतं लभेत्। प्रकाशो भगवद्भक्तिरुद्भावस्तत्र जायते। सङ्ख्यायन प्रसादाप्तं श्रीमद्भागवतं पुरा बृहस्पतिर्दत्तवान् मे तेनाहं कृष्णवल्लभः। आख्यायिकां च तेनोक्तां विष्णुरात निबोधतां ज्ञायते सम्प्रदायोऽपि यत्र भागवतः श्रुते। बृहस्पतिरुवाच इच्छां चक्रे यदा कृष्णो मायापुरुषरूपधृक् ब्रह्मा विष्णु शिवश्चापि रजसत्त्वतमो गुणैः
पुरुषास्त्रय उत्तास्थो रधिकारांस्तदादिशद उत्पत्तौ पालने चैव संहारे प्रक्रमेण तान् ब्रह्मा तु नाभि कमला दुत्पन्नस्तं व्यजिज्ञपत् ब्रह्मोवाच नारायणादिपुरुष परमात्मन्नमोऽस्तु ते त्वया सर्गे नियुक्तोऽस्मि पापीयान्मां रजोगुणः त्वत्स्मृतौ नैव बाधित तथैव कृपया प्रभो बृहस्पतिरुवाच यदा तु भगवांस्तस्मै श्रीमद्भागवतं पुरा उपदिश्य ब्रवीद ब्रह्मन् शिवस्वेनद् स्वसिद्धये ब्रह्मा तु परमा प्रीतास्तेन कृष्णाप्तये निशम् सप्तावर्णभङ्गाय सप्ताहं समवर्तयत् श्रीभागवत सप्ताह शिवनाप्तमनुरथ सृष्टिं वितनुते नित्यं स सप्ताह पुनः पुनः विष्णुरप्यर्थयामास पुमां सं स्वार्थसिद्धये प्रजानां पालने पुंसा यदनेनापि कल्पितः विष्णुरुवाच प्रजानां पालनं देव करिष्यामि यथोचितं प्रवृत्त्या च निवृत्त्या च कर्मज्ञानप्रयोजनात् यदा यदैव कालेन धर्मग्लानिर्भविष्यति धर्मं संस्थापयिष्यामि ह्यवतारैस्तदा तदा भोगार्थेभ्यस्तु यज्ञादिफलं दास्यामि निश्चितं मोक्षार्थेभ्यो विरक्तेभ्यो मुक्तिं पञ्चविधां तथा येऽपि मोक्षं न वाञ्छन्ते तान् कथं पालयाम्यहम् आत्मानं च श्रियं चापि पालयामि कथं वद तस्मा अपि पुन्मान्नाद्य श्रीभागवतमादिशत् उवाच च पठस्वेन तव सर्वार्थसिद्धये ततो विष्णुप्रसन्नात्मा परमार्थकपालने समर्थोऽभूत् श्रियामासे मासे भागवतं स्मरन् यदा विष्णु स्वयं भक्ता लक्ष्मीश्च श्रवणीरता तदा भागवतश्रावो मासेनैव पुनः पुनः यदा लक्ष्मी स्वयं वक्त्रे विष्णोश्च श्रवणीरतः मासद्वयं रसस्वादस्तदातीव शुभोभते सुशोभते अधिकारो स्थितो विष्णुर्लक्ष्मीर्निशान्तमानस तेन भागवता स्वाद तस्या भूरि प्रकाशति अथ रुद्रोऽपि तं देवं संहाराधिकृता पुरा पुमां सम्प्रार्थयामास स्वसामर्थ्यविवृद्धये रुद्र उवाच नित्ये नैमित्तिके चैव संहारे प्राकृते तथा शक्तयो मम विद्यन्ते देवदेव नमः प्रभो अत्यान्तिके तु संहारे मम शक्तिर्न विद्यते महद्दुःखं ममैतत्तु तेन त्वं प्रार्थयाम्यहं बृहस्पतिरुवाच श्रीमद्भागवतं तस्मा अपि नारायणो ददौ स तु संसेवनादस्य जिज्ञे चापि तमो गुणं कथा भागवती तेन सेविता वर्षमात्रतः
लयित्वात्यन्तिके तेन वापशक्तिं सदाशिवः। उद्धव उवाच श्रीभागवतमाहात्म्य इमामाख्यायिकां गुरोः श्रुत्वा भागवतं लब्ध्वा मुमुदेहं प्रणम्यतं। ततस्तु वैष्णवीं रीतिं गृहीत्वा मासमात्रतः श्रीमद्भागवतास्वादु मया सम्यग् निसेवितः। तावतैव बभूवाहं कृष्णस्य दयिता सखा कृष्णेनाथ नियुक्तोऽहं व्रजे स्वप्रेयसी गणे। वीरार्तासु गोपेषु स्वयं नित्यविहारिणा श्रीभागवतसन्देशो मन्मोहेन प्रयोजितः। तं यथामतिलब्ध्वा आसन् विरहवर्जिताः नाज्ञाशीषं रहस्यं च चमत्कारस्तु लोकितः। स्वरं वा सम्प्रार्थ्य कृष्णं च ब्रह्माद्येषु गतेषु मे। श्रीमद्भागवती कृष्णस्तद्रहस्यं स्वयं ददु पुरतु स्वस्थमूलस्य चकार मयि तद्दृढम्। तेनात्र व्रजवल्लीषु वसामि बदरीं गतः। तस्मान्नारदकुण्डीत्र तिष्ठामि स्वेच्छया सदा। कृष्णप्रकाशो भक्तानां श्रीमद्भागवताद् भवेत्। तदेषामपि कार्यार्थं श्रीमद्भागवतं त्वहं प्रवक्ष्यामि सहायोऽत्र त्वयैवानुष्ठितो भवेत्। श्रुत उवाच विष्णुरातस्तु श्रुत्वा तदुद्धवं प्रणतो ब्रवीत्। परीक्षिदुवाच हरिदास त्वया कार्यं श्रीभागवतकीर्तनम् आज्ञाप्योऽहं यथा कार्यं सहायोऽत्र मया तदा। श्रुत उवाच श्रुत्वैतदुद्धवो वाक्यमुवाच प्रीतमानसः। उद्धव उवाच श्रीकृष्णेन परित्यक्ते भूतले बलवान् कलिः करिष्यति परं विघ्नं सत्कार्ये समुपस्थितिः। तस्माद् दिग्विजयं याहि कलिनिग्रहमाचर। अहं तु मासमात्रेण वैष्णवीं रीतिमास्थितः श्रीमद्भागवतास्वादं प्रचार्य त्वत्सहायतः। एतान् सम्प्रापयिष्यामि नित्यधाम्नि मधुद्विषः। श्रुत उवाच श्रुत्वैवं तद्वचो राजा मुदितश्चिन्तयातुरः। तदा विज्ञापयामास स्वाभिप्रायं तमुद्धवं। परीक्षिदुवाच कलिं तु निग्रहीष्यामि तात ते वचसि स्थितः। श्रीभागवतसम्प्राप्ते कथं मम भविष्यति। अहं दोषमनुग्राह्यस्तव पादतले श्रितः। सुत उवाच श्रुत्वैतद्वचनं भूयोऽप्युद्धवस्तमुवाच। उद्धव उवाच राजंश्चिन्ता तु ते कापि नैव कार्या कथञ्चन। तवैव भगवच्छास्त्रे यतो मोक्षाधिकारिता। एतावत् कालपर्यन्तं प्रायो भगवतः श्रुतेः वार्तामपि न जानन्ते मनुष्या कर्म तत्पराः। त्वत्प्रसादेन बहवो मनुष्या भारताजिरे। श्रीमद्भागवता प्राप्तौ सुखं प्राप्स्यन्ति शाश्वतं। नन्दनन्दनरूपास्तु श्रीशुको भगवान् ऋषिः।
श्रीमद्भागवतं तुभ्यं श्रावयिष्यत्यसंशयं तेन प्राप्स्यसि राजं त्वं नित्यं धाम व्रजेशितुः श्रीभागवतसञ्चार ततो भुवि भविष्यति तस्मात् त्वं गच्छ राजेन्द्र कलिनिग्रहमाचर। च्युत उवाच इत्युक्तस्तं परिक्रम्य गतो राजा दिशां जय वज्रास्तु निज राज्ये सम्प्रति बाहुं विधाय च तत्रैव मातृभिः साकं तस्थौ भागवताशया अथ वृन्दावनी मासं गोवर्धन समीपत श्रीमद्भागवता स्वादस्तुद्धवेन प्रवर्तितः तस्मिन् स्वाद्यमाने तु सच्चिदानन्दरूपिणि प्रचकाशे हरिर्लीला सर्वतः कृष्ण एव च आत्मानं च तदन्तस्थं सर्वेऽपि ददृशुस्तदा वज्रास्तु दक्षिणे दृष्ट्वा कृष्णपादसरोरुहे स्वात्मानं कृष्णवैधूर्यान्मुक्तास्तद् भुव्यसु शोभतः ताश्च तन्मातर कृष्णे रासरात्रि प्रकाशिनी चन्द्रे कलाप्रभारूप आत्मानं वीक्ष्य विस्मिताः स्वपृष्ठविरहव्याधि विमुक्ता स्वपदं ययो येन्ये च तत्र ते सर्वे नित्यलीलान्तरं गता व्यवहारे कलुकेभ्यः सद्यो दर्शनमागता गोवर्धनानि कुञ्जेषु गोषु वृन्दावनादिषु नित्यं कृष्णेन मोदन्ते दृश्यन्ते प्रेम तत्परे। च्युत उवाच य एतां भगवत्प्राप्तिं शृणोयाच्चापि कीर्तयेत् तस्य वै भगवत्प्राप्तिर्दुःखहानिश्च जायते इति श्रीस्कान्दपुराणे स्कान्दमहापुराणे एकाशीतिसहस्रं संहितायां द्वितीये वैष्णवखण्डे परीक्षिदुद्धवसंवादे श्रीमद्भागवतमाहात्म्ये तृतीयोऽध्यायः। श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव अनंत वैकुंठ मुकुंद कृष्ण गोविंद दामोदर माधवेति। अथ चतुर्थोऽध्यायः। ऋषय ऊचु साधुसुत चिरं जीव चिरमेवं प्रसादीयादिनः साधुसुत चिरं जीव चिरमेवं प्रसादिनः श्रीभागवतमाहात्म्यमपूर्वं त्वन्मुखात् श्रुतं तत् स्वरूपं प्रमाणं च विधिं च श्रवणे वद तद्वक्तुर्लक्षणं सुत श्रोतुश्चापि तवाधुना। सुत उवाच श्रीमद्भागवतस्याथ श्रीमद्भागवतः सदा स्वरूपमेकमेवास्ति सच्चिदानन्दलक्षणं श्रीकृष्णसक्तभक्तानां तन्माधुर्यप्रकाशकं समुज्जृम्भते यद्वाक्यं विद्धि भागवतं हि तत् ज्ञानविज्ञानभक्त्यङ्गचतुष्टय परं वचः मायामर्द न दक्षं च विद्धि भागवतं च तत् प्रमाणं तस्य को वेदयनन्तस्य चरात्मनः ब्रह्मणे हरिणा तद्धेक्चतुश्लोक्या प्रदर्शिता तदानन्त्यावगाहेन स्वेप्सितावहनक्षमा त एव सन्ति भो विप्रा ब्रह्म विष्णु शिवादयः
मितबुद्ध्यादिवृत्तीनां मनुष्याणां हिताय च परीक्षित्सुखसंवादो योऽसौ व्यासेन कीर्तितः ग्रन्थोऽष्टादशसहस्रो योऽसौ भागवताविद कलिग्रागृहीतानां स एव परमाश्रय श्रोतारोऽथ निरूप्यन्ते श्रीमद्विष्णुकथाश्रया प्रवरा अवराश्चेति श्रोतारो द्विधा मता प्रवराश्चातको हंस शुको मीनादयस्तथा अवराब्रेकभूरुण्डा वृषोष्ट्राद्या प्रकृतिता अखिलोपेक्षया यस्तु कृष्णशास्त्रसुतो व्रति स चातको यथाम्बोधमुक्ते पाथसि चातकः हंस स्यात्सारमदत्ते यश्रुता विवेदात् श्रुताद् दुग्धेनैक्यं गतात्तो नाद यथा हंसो मलम्पय सुखसुष्ठुमितं भक्ते व्यासं श्रोत्रींश्च हर्षयन् सुपाठितसुको यद्वत्से इक्षकं पार्श्वं गानपि शब्दं नानिमिषो जातु करोत्यास्वानयन् स्वादयन् रसं श्रोता स्निग्धो भवेन्मीनो मीन क्षीरनिधो यथा यास्तोदन् रसिकान् श्रोतॄन् विरोत्याज्यो वृको हि सः वेणुस्वनरसासक्तान् वृकुरण्ये मृगान् यथा भूरुण्डा शिक्षयेदन्यान् श्रुत्वा न स्वयमाचरेत् यथा हिमवतः शृङ्गे भूरुण्डाख्यो विहङ्गमः सर्वं श्रुतमुपादत्ते सारसारन्धीर्वृषः स्वादो द्राक्षं खलिं चापे निर्विशेषं यथा वृषः स उष्ट्रो मधुरं मुञ्चन् विपरीते रमेतया यथा निम्बं चरत्युष्ट्रो हित्वाम्रमपि तद्युतम् अन्ये विभावो भेदाद्वयोर्भृङ्गकरादयः विज्ञेयास्तदाचारैस्तत्तत्प्रकृतिसम्भवे यस्थित्वाभिमुखं प्रणम्य विधिव त्यक्तान्दवादो हरेर्लीला श्रोतुमवेप्सते लीला श्रोतुमवेप्सते ते निपुणो नम्रोधक्लिप्ताञ्जलि शिष्यो विश्वसितो नुचिन्तनपरप्रश्नेऽनुरुक्तशुचे नित्यं कृष्णजनप्रियो निगदिता श्रोता स वै भक्तृभिः भगवन्मते रणपेक्षा सुहृदो दिनेषु सानुकम्पोय बहुधा बोन्दन चतुरो वक्ता सम्मानितो मुनिभिः अथ भारतभूस्थाने श्रीभागवत सेवने विधिं शृणोत भो विप्रायेण स्यात् सुख सन्ततिः राजसं सात्विकं चापि तामसं निर्गुणं तथा चतुर्विधं तु विज्ञेयं श्रीभागवत सेवनं सप्ताहं यज्ञवद् यत्तु साश्रमं स्वत्वरं मुदा सेवितं राजसं तत्तु बहुपूजादिशोभनं मासेन ऋतुना वापे श्रवणं स्वादसंयुतं सात्विकं यदनायासं समस्तानन्दवर्धनं
तामसं यत्तु वर्षेण सालसं श्रद्धया सुयुतं विस्मृते स्मृतिसंयुक्तं सेवनं तच्च सौख्यदम् वर्षमासदिनानां तु विमोच्य नियमग्रहम् सर्वदा प्रेमभक्त्यैव सेवनं निर्गुणं मतम् पारेक्षितेऽपि संवादे निर्गुणं तत् प्रकृतितं तत्र सप्तदिनाख्यानं तदायुर्दिनसंख्यया अन्यत्र त्रिगुणं चापि निर्गुणं च यथेच्छया यथा कथञ्चित् कर्तव्यं सेवनं भगवत् श्रुते ये श्रीकृष्णविहारैका भजनस्वादलोलुपाः भुक्तावपि निराकाङ्क्षास्तेषां भागवतं धनं येऽपि संसारसन्तापनिर्वेणमोक्षकाङ्क्षिणः तेषां भवौषधं चैतत् खलु सेव्यं प्रयत्नतः ये चापि विषया राम संसारिकसुखस्पृहा तेषां तु कर्ममार्गेण या सिद्धे साधुना खलु सामर्थ्य धनविज्ञान भावात्यन्तदुर्लभा तस्मात् तैरपि संसेव्य श्रीमद्भागवते कथा धनं पुत्रांस्तथा दारान् वाहनादि यशोगृहान् अशापत्नं च राज्यं च दद्याद् भागवते कथा इह लोके वरान् भोक्त्वा भोगान् वै मनसेप्सितान् श्रीभागवत संगेन यत्यन्ते श्रीहरिपदम् यत्र भागवते वार्ता ये च तत् श्रवणे रता तेषां संसेवनं कुर्यात् देहेन च धनेन च तदनुग्रहतोऽस्यापि श्रीभागवतसेवनं श्रीकृष्णव्यतिरिक्तं यत् तत् सर्वं धनसंज्ञितं कृष्णार्थे ते धनार्थे ते श्रोता वक्ता द्विधा मतः यथा वक्ता तथा श्रोता यत्र सौख्यं विवर्धते उभयोर्वैपरीत्येतु रसाभासे फलच्युते किन्तु कृष्णार्थिनां सिद्धिर्विलम्बेनापि जायते धनार्थेनस्तु संसिद्धिर्विधि सम्पूर्णतावसात् कृष्णार्थिनो गुणस्यापि प्रेमेव विधिरोत्तम असमाप्ते सकामेन कर्तव्यो हि विधि स्वयं स्नातो नित्यक्रियां कृत्वा प्रास्यपादोदकं हरि पुस्तकं च गुरुं चैव पूजयित्वोपचारतः ब्रूयाद् वा शृणुयाद् वापि श्रीमद्भागवतं मुदा पयसा वा हविष्येण मौनं भोजनमाचरेत् ब्रह्मचर्यमदसुप्तिं क्रोधलोभादिवर्जनम् कथान्ते कीर्तनं नित्यं समाप्तो जागरं चरित् ब्राह्मणान् भोजयित्वा तु दक्षिणाभिप्रतोषयेत् गुरवे वस्त्रभूषादि दत्त्वा गां च समर्पयेत् एवं कृते विधाने तु लभते वाञ्छितं फलम् दारागारसुतं राज्यं धनादि च यदीप्सितं परं तु शोभते नात्र सकामत्वं विडम्बनम् कृष्णप्राप्तिकरं शाश्वतप्रेमानन्दफलप्रदं श्रीमद्भागवतं शास्त्रं कलोकीरेण भासितं श्रीस्कान्दपुराण
एकाशीतिसहस्र्यां संहितायां द्वितीये वैष्णवखण्डे श्रीमद्भागवतमाहात्म्ये भागवतश्रोत्रे वक्त्रे लक्षणश्रवणविधिनिरूपणं नाम चतुर्थोऽध्यायः समाप्तमिदं श्रीमद्भागवतमाहात्म्यं। हरि ओं तत्सत्। श्रीकृष्णगोविन्द हरे मुरारे नाथ नारायण वासुदेव अनंत वैकुंठ मुकुंद कृष्ण गोविंद दामोदर माधवेति। श्रीमद्भागवताख्योऽयं प्रत्यक्ष कृष्ण एव हि स्वीकृतोऽसि मया नाथ मुक्त्यर्थं भवसागरे मनोरथो मदीयोऽयं सफल सर्वथा त्वया निर्विघ्नैव कर्तव्यो दासोऽहं तव केशवः। समाप्तमिदं श्रीमद्भागवतमहापुराणम्। जानी नजानी जसरी भए पनि श्रीमद्भागवत महापुराण आजबाट समाप्त भएको छ। अब यस्तै ग्रन्थहरूको पाठ गर्नेछु। सब्स्क्राइब गर्नुहोला।